99వ దశకం భగవన్మహిమ. విష్ణోర్వీర్యాణి కో వా కథయతు ధరణి కస్య రేణుర్మిమీతే యస్యైవాంగ్రిత్రయేణ త్రిజగదమిమితం మోదతే పూర్ణ సంపత్ యోసౌ విశ్వాని దత్తే ప్రియమిహ పరమం ధామ తస్యాభియాయాం त्वद्भक्ता यत्र मार्जञ्च मृतरस अरन्दस्य यत्र प्रवाहः आज्यायाशेषकर्ते प्रतिनिमिषन वीणाय भर्ते विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरादीनि यज्ञर्चनादौ कृष्णाद्यं दन्मयो वा महदिव महदिह महतो वर्णये सोऽयमेव प्रीतः पूर्णो यशोभिस्त्वरितमपि सरेत् प्राप्यमन्ते पदन्ते हे स्तोतारः कवीन्द्रास्तमिह खलु यथा चेतयद्वेतदैव व्यक्तं वेदस्य सारं प्रणुवत जननोपातलीला कदाभिः जानन्तश्चास्य नामान्यखिलसुखकराणीति सङ्कीर्तयध्वं हे विष्णो कीर्तनादै स्तव खलु महतस्तत्त्वबोधं भजेयं विष्णो कर्माणि सम्पश्यत मनसि सदा यैस्य धर्मानबध्नात् यानीन्द्रः सैष भृच्छः प्रियसख इव च व्यातनोक्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं विप्रेन्द्राजागरूकाः कृतबहुं न तयो यस्य निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतस्त्वन्म हिम्नो ववसानं देवश्रेयांसि विद्वान् प्रतिमुहरपि ते नाम संसामि विष्णो तं त्वां संस्तौमि नानाविधनुति वच नैरस्य लोकत्रयस्य पूर्ध्वं विभ्राजमाने विरचित वसितं तत्र वैकुण्ठलोके आपस्पृष्टादिजन्यः प्रथममयि विभो गर्भदेशे ददुस्त्वां यत्र त्वय्येव जीव जलशयन हरे सङ्गता ऐक्यमापन् तस्याजस्य प्रबोधे विनिहितमभवत्पद्ममेकं हि नाभौ दिक्पृत्रं यत्कलाहुः कनकधरणि भृत्करण्यकं लोकरूपं हे लोका विष्णुरे त्वद्भुवन मजनयन्तन्न जानीद यूयं युष्माकं ह्यन्तरस्तं किमपि तदपरं विज्यते विष्णुरूपं निहारप्रख्यमाया परिवृतमनसो मोहितानामरूपैः प्राणप्रीचेकतृप्ताश्चरदमकपराहन्तनेश्च मुकुन्दे नामक्षां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रत्रोम्यापि तिष्ठन् परिमितविवरे भासि चिन्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रयादिष्वा विष्णोर्गुद्गत्ततत्त्वादमृत सुखरसञ्चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दददपि च ततो निर्घान्तनन्तशुद्धज्ञानात्मवर्तते वर्तसे त्वं तव खलु महिमा सोऽपितावान् किमन्यत् स्तोकस्ते भागयेवाखिल भुवनतया दृश्यते त्रस्य कल्पं भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकशत्वं व्यक्तं चाप्येतदेव स्फुटममृतरसाम्भोधिकल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्तीं मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां कृष्णरोगात्. गुरुवायूरप्पा शरणं शरणं.